साहित्यदर्पणे ननु कश्चिदेव अंशः अत्र दुष्टः न पुनः सर्व एव इति चेत् तर्हि यत्रांशे दोषः सः अकाव्यत्वप्रयोजकः, यत्र ध्वनिः सः उत्तमकाव्यत्वप्रयोजकः इत्यंशाभ्याम् उभयतः आकृष्यमाणमिदं काव्यम् अकाव्यं वा किमपि न स्यात्। एतावत्पर्यन्तं दृष्टमासीत्। उभयतः आकृष्यमाणमिदं किमपि न स्यात् इत्यस्ति। न च कञ्चिदेव अंशं काव्यस्य दूषयन्तः श्रुतिदुष्टादयः दोषाः किं तर्हि सर्वमेव काव्यं। श्रुतिदुष्टादयः दोषाः सप्तमपरिच्छेदे उच्यन्ते। अस्मिन्नेव ग्रन्थे दोषाः बहवः उक्ताः सन्ति, शतशः उक्ताः सन्ति। प्रकृतश्लोके दृष्टः दोषः अपि तत्र अस्ति। एते दोषाः श्रुतिदुष्टप्रवृत्तयः काव्यस्य कञ्चन अंशं कञ्चन खण्डं भागं दूषयन्तः न दोषाः, समग्रं काव्यं दूषयन्तः दोषाः। समग्रं काव्यं दूषयन्तः दोषाः इति कथं ज्ञायते? रसापकर्षकः दोषः इत्युच्यते। रसस्य अपकर्षकः दोषः। काव्यस्य आत्मभूतः रसः यदा दूष्यते केनचित् अनुचितेन अंशेन तदा समग्रं काव्यं दूषितम् इत्यर्थः। सर्वमेव काव्यं दूषयन्ति इति कारणात् श्रुतिदुष्टादयः दोषाः। तथा हि काव्यात्मभूतस्य रसस्य अनपकर्षकत्वे तेषां दोषत्वमपि नाङ्गीक्रियते। श्रुतिदुष्टादयः केचन दोषाः। श्रुतिदुष्टादयः नाम ह्यः किञ्चित् दृष्टमासीत् अस्माभिः। अनुचितवर्णप्रयोगः भवति श्लोके। शृङ्गारकरुणादयः कोमल अर्थाः प्रतिपाद्यन्ते, तदा तीक्ष्णवर्णप्रयोगः भवति चेत् श्रुतिदुष्टः इति दोषः। श्रुतिर्नाम श्रवणेन्द्रियम्। श्रवणकाले किञ्चित् क्लेशः भवति कर्कशवर्णप्रयोगे सति। श्रुतिदुष्टादयः दोषाः सर्वत्र न दोषाः, सर्वत्र न दोषाः। यत्र काव्यस्य आत्मभूतं रसं दूषयन्ति तत्र दोषः। रसदूषकत्वे सति दोषत्वम् अङ्गीक्रियते। रसदूषकत्वे सति दोषत्वं भवति। रसपोषकत्वे सति गुणः। तस्मात् श्रुतिदुष्टप्रवृत्तयः शाश्वतरूपेण न दोषाः। यथा लोके मशी भवति, मशी सर्वत्र न दोषः। मशीलेपः यत्र आवश्यकः अस्ति तत्र गुणः एव खलु। यत्र नावश्यकः तत्र दोषः।
सत्यं तथैव औचित्येन प्रयोगः क्रियते चेत् गुणः भवति, अनौचित्येन प्रयोगः भवति चेत् दोषः भवति। तावदेव तात्पर्यं तत्र। अनौचित्याद् हृदे नान्यद् रसभङ्गस्य कारणम्। प्रसिद्धौचित्यबन्धस्तु रसस्योपनिषत् परा इति उक्तमस्ति ध्वनिकारेण। श्रुतिदुष्टादयः दोषाः ते अनित्यदोषाः इति भवन्ति। यतोहि शाश्वतरूपेण दोषत्वं नास्ति तेषां। शृङ्गाररसे, करुणरसे, हास्यरसे दोषः, तर्हि वीररसे गुणः, वीररसे गुणः, तस्मात् अनित्यदोषः तत् लीष्ट् मध्ये अन्तर्भवति। विधेयाविमर्शदोषः नित्यदोषः, सर्वत्र एव दोषः। रसः यः कोऽप्यस्ति दोष एव खलु। वक्तव्यः अर्थः अन्यथा उच्यते चेत् कथं शक्यते तत्? नित्यदोषः अयं। नित्यदोषः। श्रुतिदुष्टादयः दोषाः कदा? शृङ्गारादिषु दोषाः, वीररौद्रादिषु गुणाः। तस्मात् शाश्वतरूपेण ते न दोषाः, अनित्यदोषाः। एवं भवति। विधेयाविमर्शदोषस्तु सर्वदा एव दोषः, शाश्वतरूपेण अयं दोषः। यतोहि वक्तव्यः अर्थ एव अन्यथा भवति। तस्मात् एतेन दोषेण सर्वथा एव रसदूषणं भवति। रसदूषणं भवत्येव। नित्यदोषः अयम्। अनित्यदोषः नित्यदोषः इति दोषव्यवस्था कृता अस्ति सप्तमपरिच्छेदे। अनित्यदोषाः अपि काव्यस्य यं कञ्चन भागं दूषयन्ति इति कारणात् न दोषाः, काव्यस्य आत्मानमेव दूषयन्ति इति कारणात् दोषाः। कस्मिंश्चित् भागे स्थित्वापि काव्यात्मभूतं शृङ्गारादिभावमेव दूषयति, तस्मात् दोषः। रसापकर्षकत्वे दोषः, रस उत्कर्षकत्वे गुणः। अपकर्षणं दृश्यते वा, तस्य किञ्चित् न्यूनीकरणं, त्रुटीकरणं दृश्यते वा, तर्हि दोषः। पोषणं दृश्यते वा, गुणः। विधेयाविमर्शः इति अयं नित्यदोषः। सः समग्रं काव्यमेव दूषयति। कस्मिंश्चित् भागे स्थितः अपि समग्रं काव्यं दूषयति। किमर्थं काव्यं दूषयति? काव्यस्य आत्मा एव दूषितो भवति, रसः। तदेव ह्यः मया उक्तं। जीवात्मा एव उन्मत्तः चेत् अयं जनः सम्यक् अस्ति इति वक्तुं शक्यते वा? न शक्यते। समग्रतया एषः परास्तो भवति, त्यक्तो भवति अस्माभिः। तद्वत् भवति। पूर्वपक्षी तथा समाधानं प्रदत्तवान्, कञ्चिदेव अंशं दूषयन्ति इति कारणात् समग्रकाव्यस्य दोषः इति मा चिन्तयतु। तथा वक्तुं न शक्यते। काव्यस्य आत्मानमेव दूषयति अयं दोषः। काव्यस्य आत्मदूषणे सति समग्रकाव्यस्य एव दूषणम् इत्यर्थः। तस्मात् कश्चिदेव अंशः अत्र दुष्टः इति त्वया पैचवर्क न कर्तव्यं। रोड मध्ये पैचवर्क क्रियते खलु। पैचवर्क इति ज्ञायते वा? टार् रोड मध्ये गर्तः भवति, केवलं तत्र एव किञ्चित् कार्यं क्रियते तत्परं।
मार्गकालैः तत्रैव किञ्चित् एवं क्रियते, सम्यक् न क्रियते, मृत्तिका किमपि स्थाप्यते, तस्य पैच वर्क इत्युच्यते। एवं पैच वर्क मा प्रदर्शयतु भवान्। अत्र समग्रं काव्यं दूषयति अयं दोषः। काव्यात्मभूतस्य रसस्य अनपकर्षकत्वे अपकर्षणं तस्य त्रुटिं न करोति चेत् तेषां दोषत्वमपि नाङ्गीक्रियते, करोति चेत् दोषत्वम् अङ्गीक्रियते। काव्यात्मभूतस्य रसस्य अपकर्षकत्वं तस्य न्यूनीकारकत्वम् अस्ति चेत् दोषः स्यादेव अवश्यम्। अन्यथा नित्यदोषानित्यदोषत्व व्यवस्थापि न स्यात्। एवं नयः न अङ्गीक्रियते चेत् साहित्यशास्त्रसम्प्रदाये एवं व्यवस्था अस्ति, केचन दोषाः नित्याः केचन अनित्याः इति व्यवस्था अस्ति। सा व्यवस्था न स्यात्। अपकर्षणं कस्य इति चिन्तयामः। माइनस पॉइंट कुत्र उत्पद्यते? कस्मिंश्चित् शब्दे वर्णे उत्पद्यते तथा न, रसे उत्पद्यते चेत् दोषः, रसे न उत्पद्यते चेत् न दोषः। तदुक्तं ध्वनिकृता, ध्वनिकारः उक्तवान् एतत् श्रुतिदुष्टादयो दोषाः अनित्या ये च दर्शिताः ध्वन्यात्मन्येव शृंगारे तेहेया इत्युदाहृताः। श्रुतिदुष्टादयः अनित्याः दोषाः, नित्याः न अर्थात् यत्र यत्र सम्भवन्ति तत्र तत्र न दूषकाः ते अंशाः। यत्र ध्वन्यात्मनि शृंगारे, ध्वनिर्नाम उत्तमकाव्यं, ध्वनिशब्दस्य उत्तमकाव्यम् इत्यर्थः। उत्तमकाव्यस्य आत्मभूतत्वेन यदि शृंगारः अस्ति तर्हि श्रुतिदुष्टादयः न भवेयुः। भवन्ति चेत् दोषः। तीक्ष्णवर्णप्रयोगः भवति चेत् दोषः। शृंगारः यत्र प्रधानतया वर्ण्यमानः अस्ति, ध्वनेः आत्मा उत्तमकाव्यस्य आत्मभूतः शृंगारः यत्र अस्ति, शृंगाररसः, तत्र तीक्ष्णशब्दप्रयोगः क्रियते चेत् अवश्यं दोषः, अन्यत्र न दोषः। पश्यतु, रसदूषकत्वे सति दोषत्वम् अङ्गीकृतं, तदपि स्पष्टम्। दूषकत्वं नास्ति चेत् न दोषः। तथा तादृशाः केचन अंशाः सन्ति, ते केषुचित् स्थानेषु दोषकारकाः, केषुचित् स्थानेषु गुणकारकाः, तस्मात् अनित्यदोषाः। श्रुतिदुष्टादयः दोषाः अनित्याः ये च दर्शिताः, साहित्यशास्त्रसम्प्रदाये दर्शिताः सन्ति, ते प्रधानतया यत्र काव्ये शृंगारः अस्ति तत्र दोषाः इत्युच्यते, सर्वदा एव दोषाः। किंच एवं काव्यं प्रविरलविषयं निर्विषयं वा स्यात् सर्वथा निर्दोषस्य एकान्तम् असंभवम्। काव्यप्रकाशकारेण उक्तम् अदोषौ शब्दार्थौ काव्यं, तथा उच्यते चेत् अन्यः अपि आक्षेपः सम्भवति।
अत्यन्तं निर्दुष्टं काव्यं दोष एव नास्ति सर्वथा दोषशून्यं काव्यम् इति तु बहु रेरेस्ट् भवेत्, बहु रेरेस्ट्। प्रविरल विषयं नाम अत्यन्तं विरलं, बहु रेर्, अन्वेषणीयं बहुत्र, अन्विष्य कुत्रचित् लब्धुमर्हामः, तावदेव। अथवा निर्विषयं वा स्यात् तत् अवश्यं लोके न स्यात्, दोषशून्यं काव्यमिति न लभ्येत। अदोषौ सगुणौ सालंकारौ शब्दार्थौ काव्यमिति लक्षणमुच्यते चेत् अदोषौ शब्दार्थौ काव्ये न स्यात्। कालिदासादीनां काव्ये दोषः अन्वेषणीयः चेत् भवति, लभ्यते। कालिदासादीनां ग्रन्थे अपि दोषः अन्वेष्टुं शक्यः, दोषः दर्शनीयः एव इति हठः अस्ति चेत् शक्यः, तद्दृष्ट्या कथय। निर्दुष्टं काव्यं निर्विषयं नाम स्थानरहितमेव स्यात्। निर्दोषस्य काव्यस्य स्थानं लोके नास्ति। किं दर्शयितुं शक्यते, सत्यम्। वागर्थाय सम्पृक्तो इत्यादिषु अपि दर्शयितुं शक्यते। तत्र वागर्थाय सम्पृक्तौ वागर्थप्रतिपत्तये इत्यस्ति खलु, तस्य वाक् प्रयुक्तः यः शब्दः अस्ति तस्य एव पुनः प्रयोगे निमित्तमावश्यकम्। उक्तस्य अर्थस्य एव परामर्शे सः एव शब्दः प्रयोक्तव्यः इति नियमः। रक्त एव सूर्यः अस्तं गच्छति, सूर्यः रक्त एव उदेति, रक्त एव अस्तं गच्छति। रक्तः एव सूर्यः उदेति, शोणः सन् अस्तं गच्छति, न प्रयोक्तव्यम्। यतोहि प्रथमं स्पृष्ट एव अर्थः अत्र स्पृश्यमानः अस्ति, तस्मात् पर्यायशब्दप्रयोगः न कर्तव्यः। तादृशस्थले प्रयुक्तः शब्दः प्रयोक्तव्यः। कालिदासः तथा न कृतवान्। वागर्थाय सम्पृक्तौ वागर्थप्रतिपत्तये, अत्र वागर्थ इति शब्दस्य पुनः प्रयोगे किं बीजं? दोषः। दोषः वक्तव्य एव चेत् सर्वस्मिन् श्लोके दोषः वक्तुं शक्यः। तच्छन्दो दोषः वा लभ्यते अन्ततः, कोऽपि दोषः नास्ति। बहु सम्यक् उक्तं, निर्विषयं स्यात्, तस्य स्थानमेव न स्यात्, निर्दुष्टस्य काव्यस्य अवकाशः एव न स्यात् जगति। त्वदुक्तलक्षणरीत्या काव्यं परिशीलयामश्चेत् एवं स्थितिः अस्ति। सर्वथा निर्दोषस्य एकान्तम् असम्भवात्। सर्वथा सकलदृष्ट्या निर्दोषस्य काव्यस्य एकान्तम्, एकान्तं नाम एकत्र असम्भवात्। तस्मात् दोषशून्यौ शब्दार्थौ काव्यमिति यदुक्तं, लक्षणं न जानाति इत्यर्थः। यत्किमपि ऐडियलिस्टिक् जनाः भवन्ति खलु, किमपि कथयति, नियमं बहु कथयति, नियमः केनापि कर्तुं न शक्यः, परिपालयितुं न शक्यः। कम्युनिस्ट् जनाः सर्वसमानता इत्युच्यते, किन्तु यः मुख्यमन्त्री यः भवति, चीफ् मिनिस्टर् भवति, तस्यैव ड्रैवर् भवति। किमर्थं ड्रैवर् भवति? सर्वसमानता दृष्टिवन्तः किमर्थं ड्रैवर् स्वयं ड्रैविङ्ग् करोतु, अथवा यः
ड्रैवर् अस्ति तमेव चीफ् मिनिस्टर् स्थाने स्थापयतु, एकसप्ताहपर्यन्तं भवतु, सः अस्ति। समानता खलु। जगति यत् न सम्भवति तदपि उच्यते। एतत् पंडितं मन्यानाम् अयं वृत्तान्तः। अपण्डितः आत्मानं पंडितं मन्यते, पंडितं मन्या इति वैयाकरणः उक्तवन्तः। अपण्डितः आत्मानं पंडितं मन्यते, पंडितमानी। कम्युनिस्ट् जनाः काव्यप्रकाशकारस्य तथा जातमिदानीम् अदोषः श्रवणे बहु सौन्दर्यम् अनुभूयते। ओ सत्यं, दोषः न भवेत् दर्शयतु। कंठशोभा प्रदर्शनं मा करोतु सभायां। तदा काव्यप्रकाशकारपक्षीया केचन शूराः केचन तथा वर्तन्ते पक्षे, केचन वर्तन्ते। ते उक्तवन्तः ननु ईषदर्थे नञः प्रयोगः। अस्माभिः अदोषौ इति शब्दप्रयोगः कृतः खलु, अस्मद्ग्रन्थकृता तथा कृतम्। अदोषौ अदोषौ इत्यत्र नञ् प्रयोगः अस्ति। नञ् प्रयोगः अस्ति। नञः षडर्थाः सन्ति। अत्र तु नञः ईषदर्थे प्रयोग, स्वल्पार्थे प्रयोगः। तत्सादृश्यम् अभावश्च तदन्यत्वं तदल्पता, तत्सादृश्यमभावश्च तदन्यत्वं तदल्पता अर्थद्वयमस्ति पुनः। षडर्थाः तत्सादृश्यं तदभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नञर्थाः षट्प्रकीर्तिताः। अप्राशस्त्यं विरोधश्च नञर्थाः षट्प्रकीर्तिताः। षट्सु अर्थेषु नञ् प्रयोगः। अल्पार्थे अत्र प्रयोगः। अस्मिन् वर्षे वृष्टिरेव नास्ति इति प्रयुज्यते। वृष्टिरेव नास्ति नाम एकापि वृष्टिः नास्ति इति न अर्थः। यावदावश्यकी वृष्टिः अस्ति, यावती वृष्टिः स्यात् प्रतिवर्षं, तावती वृष्टिः न जाता। वृष्टिः नास्ति स्वल्पार्थे। किंचित् वृष्टिः जाता, तस्मात् अवृष्टिः। अयं छात्रः नैव पठति, न किंचित् पठति, अपठति, ग्रन्थमेव न वीक्षते इति न अर्थः। यावदावश्यकं तावत् नास्ति इति कारणात् नञ् प्रयोगः कृतः। स्वल्पार्थे खलु। तथा एव स्वल्पार्थे अभावार्थे अपि प्रयुज्यते। अभावार्थे अपि नञ् प्रयुज्यते। स्वल्पार्थे अपि प्रयोगः अस्ति। कारिका एव तथा कथ्यते, षडर्थाः नञः। ननु ईषदर्थे नञः प्रयोगः। दर्पणकारः परामर्शम् अकृत्वा खण्डयन्नस्ति इति ते आरोप्य एवमुक्तवन्तः। नञः षडर्थाः सन्ति, षट्सु अर्थेषु अत्र अल्पार्थः स्वीक्रियते। तदा वृथा एव तत्र यन्त्रे हस्तं दत्तवन्तः इव जाता। यन्त्रे वृथा हस्तं, मम हस्तः दृढीयान् अस्ति पश्यतु इति दर्शयितुं यन्त्रे हस्तं दत्तवान्, तथैव जातम्। काव्यप्रकाशकारः नागतः गोष्ठीं प्रति, आहूतः। वैद्याः उक्तवन्तः प्रयाणं न कर्तव्यं, BP अस्ति, तस्मात् सः कश्मीरे एव अस्ति।
तत् ओरिस्सा मध्ये चलति गोष्ठी, कलिङ्गदेशे, कश्मीरदेशे एव अस्ति सः। एवमासीत्। काव्यप्रकाशकारः बुद्धिमान्। यदा खण्डनकार्यम् आरब्धम् अस्वास्थ्यं प्रदर्शितवान्, गतवान्। वैद्याचके गच्छतु इति उक्तवन्तः, गतः। सप्ताहपर्यन्तं न स्थितः। अनुयायिनः तिष्ठन्ति, अहम् इदानीं गच्छामि इत्युक्ते गतः। वृद्धः खलु। ज्येष्ठाः तथैव एस्केप् भवन्ति, दोषं कुर्वन्ति, एस्केप् भवन्ति। अनुयायिनः मध्ये पीडिताः भवन्ति। इदानीं किं जातं? नञर्थे अल्पार्थे प्रयोगः नञः, तर्हि अदोषौ शब्दार्थौ, अदोषौ सगुणौ सालङ्कारौ शब्दार्थौ काव्यम् इति जातम्। तर्हि ईषद्दोषौ काव्ये अवश्यं स्याताम् इति भवति। कश्चित् दोषः काव्ये भवेदेव, तथा सम्भवति खलु। ईषद्दोषौ शब्दार्थौ काव्यमित्युक्ते निर्दोषयोः काव्यत्वं न स्यात्। पश्यतु, मया उक्तं यन्त्रे हस्तं वृथा। दोषः मास्तु, किञ्चिदपि मास्तु एव इति उच्यते चेत् प्राय 99.9% साहित्यभागः त्यक्तव्यः दोषवत्वात्, काव्यं न। स्वल्पार्थे नञ् प्रयोगः इति स्वीक्रियते चेत् ईषद्दोषौ सगुणौ सालङ्कारौ शब्दार्थौ काव्यम् इति जातं, पूर्णं वाक्यं, लक्षणवाक्यं। तर्हि ईषद्दोषः अवश्यं स्यात् काव्ये इति लक्षणार्थः सिद्धः। तर्हि ईषद्दोषं कृत्वा एव कविः काव्यं कुर्यात् इति भवति। काव्यप्रकाशकारः तावत् न चिन्तितवान् वा? केचन तथा ज्येष्ठपुरुषवत् कृत्वा केवलं धौती धरति, वैट् ऐरन् कृतं धौती धरति, अन्तः नास्ति। ननु ईषदर्थे नञः प्रयोगः इति चेत् तर्हि ईषद्दोषौ शब्दार्थौ काव्यमित्युक्ते निर्दोषयोः काव्यत्वं न स्यात्। दोषशून्यस्य काव्यत्वं न संगृह्यते, न सम्पद्यते, तत् काव्यं न इति भवति। तर्हि इदानीं किञ्चित् बुद्धिप्रयोगं करोति पूर्वपक्षी। सति संभवे ईषद्दोष, कदाचित् ईषद्दोषः अस्ति चेदपि स्वीकारः कर्तव्यः। संभवे सति ईषद्दोषौ शब्दार्थौ काव्यम्, अन्यथा दोषशून्यौ शब्दार्थौ काव्यम्। एवं किञ्चित् मोडिफै कृतवान् सः ग्रन्थकारः न कृतवान्। ग्रन्थकारस्य समर्थनं कर्तव्यमस्ति खलु, तदर्थं बहु ट्रै क्रियते। पोलिटिकल् जनाः तथैव कुर्वन्ति। पक्षे कश्चन किमपि मूर्खकार्यं करोति, तस्य समर्थनं तत्पक्षीयैरन्यैः कर्तव्यं भवति। एवं चलति खलु। न तेन तथा कृतम् अथापि एवं किमपि वदति। दोषः कृतः इति प्रत्यक्षं दृश्यते, अथापि समर्थनम् अन्यः करोति। कर्तुं न इच्छति वस्तुतः, पक्षस्य मानभङ्गः मा स्यात् इति कारणात् तथा किमपि करोति। दोष एव इति जानाति, आत्मना जानाति।
किन्तु सः तत् कष्टे पतितो केनचित् दोषः क्रियते, सः दोषः न इति समर्थनीयं यदस्ति तत् तस्मिन् कष्टे पतति अपरः जनः। तद्वत् जातम्। सति संभवे ईषद्दोषौ इति चेत् एतदपि काव्यलक्षणे अवाच्य, काव्यलक्षणे एतत् न वक्तव्यम्। रत्नादिलक्षणे कीटानुवेद वेदादि परिहारवत् सत्यम्। एवमेव बहु सम्यक् उक्तवान् दर्पणकारः। काव्यप्रकाशकारः पक्षः पूर्णतया पतितः अस्ति। ईषद्दोषति संभवे ईषद्दोषौ शब्दार्थौ काव्यम् इत्यादिकं काव्यलक्षणेन वक्तव्यम्। लक्षणं भवतः गुरुणा न ज्ञायते। तटस्थलक्षणं स्वरूपलक्षणम् इति लक्षणद्वयमस्ति। तटस्थलक्षणस्य गच्छल्लक्षणम् इत्यपि कथयति। तटस्थलक्षणं तात्कालिकं। यज्ञदत्तस्य गृहं कुत्र इति कश्चन पृच्छति। यज्ञदत्तस्य गृहं कुत्र अस्ति अत्र इति पृच्छति। गृहाणि नाना सन्ति, कुत्र किं गृहम् इति पृष्टवान्। तदा मार्गप्रदर्शकः उक्तवान्, एवं तत्र पश्यतु, कश्चन काकः कस्मिंश्चित् गृहे दृश्यते, उपरि दृश्यते। गृहोपरि काकः दृश्यते खलु, तदेव गृहम्। काकवत् देवदत्तस्य गृहम्, काकयुक्तमस्ति देवदत्तगृहं। तर्हि देवदत्तस्य गृहं यदस्ति तस्य लक्षणं कर्तुं शक्यते वा? शाश्वतरूपेण काकयुक्तं देवदत्तगृहं लक्षणम् एकं तत् कर्तुं न शक्यं। काकः क्षणाभ्यन्तरे गच्छति स्थानं त्यक्त्वा। तत् तात्कालिकं, तत् तटस्थलक्षणम् इत्युच्यते। स्वरूपलक्षणं भिन्नं। स्वरूपं नाम असाधारणधर्मः। असाधारणधर्मः नाम केवलं तस्मिन् पदार्थमात्रे विद्यमानः, तद्भिन्नपदार्थे अविद्यमानः धर्मः। सः असाधारणधर्मः। साधारणः नाम कामन् इति जातं खलु। केवलं तस्मिन् पदार्थमात्रे विद्यमानः असाधारणधर्मः। असाधारणप्रतिपादकं लक्षणं स्वरूपलक्षणं भवति, तदावश्यकम्। असाधारणधर्मः वक्तव्यः। पृथिव्याः किं लक्षणं? गन्धवत्वं पृथिव्याः लक्षणं। गन्धवत्वम् अन्यत्र न दृश्यते। पृथिवी भिन्नस्थले गन्धवत्वं न दृश्यते। तस्मात् गन्धवत्वं पृथिव्याः स्पेशालिटी। एतत् स्पेशालिटी अपरपदार्थे नास्ति। पृथिवी भिन्ने पदार्थे न दृश्यते। तस्मात् गन्धवत्वं पृथिव्याः असाधारणधर्मः। असाधारणधर्मप्रतिपादकं लक्षणं भवति। यत्किञ्चित् स्वीकृत्य लक्षणमित्युच्यते चेत् न भवति। लक्षणवाक्ये यत्किञ्चित् न वक्तव्यम्। पृथिव्याः लक्षणं किम् इति चेत् मृत्तिकारूपेण, कदाचित् शिलारूपेण, कदाचित् वृक्षरूपेण स्थितं सत् गन्धवत्वम् एवं किमपि उच्यते। तदा लक्षणवाक्येन वक्तव्यम्। शास्त्रज्ञानं नास्ति इत्यर्थः। तव गुरुः यः तस्य शास्त्रज्ञानं नास्ति इति भवति। मम्मटाचार्य महोदयस्य यतोहि रत्नलक्षणं वक्तव्यं, तत्र कीटानुवेदादि अंशाः न उच्यन्ते।
कीटानुवेदः नाम कीटैः क्रियमाणा क्षतिः त्रुटिः स्क्रैच इत्युच्यते खलु। रत्नं यद्भवति तमपि केचन जन्तवः रन्ध्रीकुर्वन्ति। तादृशाः जन्तवः सन्ति। कश्चन जन्तुः अस्ति स्वर्णं खादति। कीटाः ते जन्तवः। रत्नलक्षणं वक्तव्यं। रत्नम् एवं रत्नमासीत्, रत्ने अत्र स्क्रैच अस्ति, कथञ्चित् जातं, स्क्रैच उत्पन्नमस्ति, रत्नलक्षणं वक्तव्यम्। प्रकाशवत्वे सति स्क्रैच वत्वे सति शिलात्वम् इति उच्यते वा? तद् न वक्तव्यम्। प्रकाशवत्वे सति शिलात्वं रत्नलक्षणं समाप्तम्। प्रकाशवती शिला केवलं रत्ने एव अन्वेत, न अन्यत्र अन्वेत। सूर्ये अन्वेत, न अन्वेत, सूर्यः न शिला। शिलायाम् अन्वेति, शिलायां प्रकाशः नास्ति। प्रकाशवत्वे सति शिलात्वं रत्नलक्षणं। तत्र स्क्रैच प्रकाशवत्वे सति स्क्रैचवत्वे सति शिलात्वम् एतत् न वक्तव्यम्। तत्तल्लक्षणे न, तत् स्वरूपलक्षणं न। यतोहि एतत् स्क्रैच अस्ति, एतत् स्क्रैच क्षतिः रत्नस्य रत्नत्वमेव न नाशयति। रत्नस्य यत् क्वालिटी अस्ति तत्र तारतम्यं जनयति। क्वालिटी मध्ये तारतम्यं सम्भवति क्षतिद्वारा। रत्नत्वमेव न नश्यति। रत्नत्वस्य नाशः तत्र न भवति। एवम् एव कस्मिंश्चित् काव्ये कुत्रचित् दोषः अस्ति, काव्यमेव न इति न वक्तव्यं। तत् काव्यमेव यदि दोषः भवति लो भवति। दोषवत्वं पदार्थस्य मौल्यं किञ्चित् दूषयति। पदार्थस्य यत् वेल्यू भवति तत् किञ्चित् न्यूनी भवति। पदार्थः एव न इति न। तथा न वक्तव्यम्। एवं काव्ये दोषः अस्ति चेत् क्वालिटी किञ्चित् न्यूनं भवति। किन्तु काव्ये काव्यत्वसम्पादकः कश्चन धर्मः इति प्रश्नः। काव्ये काव्यत्वसम्पादकः धर्मः तद् दोषादिग्रहणं किमर्थं वृथा। काव्यप्रकाशकारः लक्षणं न जानाति। तेन उक्तं रत्नादिलक्षणे वक्तव्ये कीटानुवेदादिपरिहारः क्रियते केनचित् बुद्धिमता। बुद्धिमान् कश्चन रत्नलक्षणं कथयति चेत् कीट अनुवेदः नाम कीटेन क्रियमाणः रन्ध्रः अनुवेदः इत्युच्यते। तस्य परिहारः नाम त्यागः। कीटानुवेदादिपरिहारः क्रियते। तद्वत् काव्यलक्षणे वक्तव्ये श्रुतिदुष्टादिदोषः अपि परिहरणीयः, त्याज्यः अस्माभिः लक्षणवाक्ये। लक्षणवाक्ये दोषस्य ग्रहणं न कर्तव्यम्। मानवस्य किं लक्षणम् इति चेत् बुद्धिमत्वे सति प्राणित्वम् एवं किमपि वक्तव्यम्। तत्र दोषः न वक्तव्यः। दुष्टं कार्यं करोति चेत् पापकर्मवत्वम् एवं किमपि अरे तत् किमर्थं कथयति। तथा जातम् इदानीम् एतत्
तन्न भवेत्। रत्नादिलक्षणे वक्तव्ये किं जातं? कीटैः क्रियमाण अस्य रन्ध्रस्य परिहारः, अनुवेदः नाम रन्ध्रीकरणम्, अनुवेदः, तस्य परिहारः नाम त्यागः। तद्वत् काव्यलक्षणे वक्तव्ये अपि दोषाणां त्यागः कर्तव्यः। एषा ग्रन्थकार सम्यक् न दत्तवान्। सति संभवे ईषद्दोषौ इति चेत् एतदपि काव्यलक्षणे अवाच्यं, रत्नादिलक्षणे कीटानुवेदादि परिहारवत् इति वाक्यस्य पूर्णविरामः भवेत्। तथा अस्ति वा तत्र? तथा भवेत्, तत्र तथा न हि कीटानुवेदादयः रत्नस्य रत्नत्वं व्याहन्तुम् ईशाः, कीटानुवेदादयः रत्नस्य दोषाः, कीटेन कृता रन्ध्रप्रवृतयः क्षतयः त्रुटयः रत्नस्य रत्नत्वं व्याहन्तुं, रत्नस्य रत्नत्वं नाशयितुं न ईशाः न समर्थाः। दोषः अस्ति चेत् रत्नस्य रत्नत्वमेव न गच्छति। कस्यचित् गोः शृङ्गं भग्नमस्ति, गौः एव न इति न। शृङ्गं भग्नं चेत् दोषः, अङ्गम् ऊनं खलु, दोषः इति वक्तुं गौः एव न इति निर्णयः न कर्तव्यः, सः सम्यक्। कीटानुवेदादयः दोषाः रत्नस्य रत्नत्वमेव व्याहन्तुं नाम नाशयितुं न ईशा न समर्थाः। तर्हि किं कर्तुं समर्थाः? उपादेयतारतम्यमेव कर्तुं समर्थाः। उपादेयतारतम्यं नाम तत्र ग्राह्ये तद्वस्तुग्रहणकाले तारतम्यम्, उच्चत्वं नीचत्वं, एतद् उन्नतस्तरीयं, फस्ट् क्वालिटी, सेकेंड क्वालिटी, थर्ड क्वालिटी एवं भवितुमर्हति। तारतम्यं कुर्वन्ति दोषाः, किन्तु वस्तुनः वस्तुत्वमेव न नाशयति। कश्चन मानवः मूकः भवति, कश्चन अन्धः भवति, कश्चन पङ्गुर्भवति, एवं दोषाः भवन्ति। दोषः अस्ति इति कारणात् मानव एव न इति न, दोषयुक्तः मानवः। तर्हि मानवस्य मानवत्वसम्पादकः कश्चन विलक्षणधर्मः अस्ति, स तु तत्र अस्ति। एवं काव्ये काव्यत्वसम्पादकः कश्चन विलक्षणधर्मः अस्ति। सः धर्मः सामान्यः न झटिति न ज्ञायते। स्वरूपलक्षणं सामान्यैः कर्तुं न शक्यते। उदाहरणम्, उत्पीठिकाया लक्षणं वदतु। अतिव्याप्ति अव्याप्ति असंभवरूप दोषत्रय वर्जितं लक्षणं भवेत्। द्वारस्य किं लक्षणं? न शक्नुमः। बहुप्रयासः कर्तव्यः भवति, कदाचित् भवति। गोवलक्षणं कृतवन्तः, महिषस्य किं लक्षणं? शास्त्रग्रन्थेषु अपि तथैव, पूर्वग्रन्थेषु अस्ति यद् तदेव स्वीक्रियते। स्वयं कर्तुं न पारयन्ति पण्डिताः अपि। निर्दुष्टं लक्षणं कर्तव्यं चेत् क्लिष्टमस्ति। रत्नस्य लक्षणं मया एव कृतं लक्षणं। प्रकाशवत्वे सति शिलात्वं, तद् मया एव निर्मितं रत्नलक्षणं। द्वारलक्षणं कथयति न भवति। शिलालक्षणं, मृत्तिकालक्षणं तथा सरलं नास्ति।
काव्यमपि तथैव तस्य किमपि केवलं काव्यमात्रे विद्यमानः विलक्षणः कश्चन धर्मः अस्ति। सः धर्मः यदा ज्ञायते तदा लक्षणं वक्तुं शक्यते। उपादेयतारतम्यम् उपादेयं नाम ग्राह्यं स्वीकार्यं तत्र तारतम्यं जनयन्ति दोषाः सत्यम्। वस्त्रमस्ति चेत् अत्र दोषः अस्ति चेत् तस्य क्वालिटी लो भवति। वस्त्रमेव न इति न क्वालिटी लो भवति तारतम्यं जनयन्ति। श्रुतिदुष्टादयोऽपि काव्यस्य काव्यत्वं व्याहन्तुं न ईशाः केवलं तारतम्यं जनयितुम् ईशाः। तदेव उक्तं तद्वत् अत्र श्रुतिदुष्टादयोऽपि काव्यस्य काव्यत्वं व्याहन्तुं न ईशाः तारतम्यमेव कर्तुम् ईशाः इत्यर्थः। उक्तञ्च केनचिदुक्तं कीटानुविद्धरत्नादिसाधारण्येन काव्यता दुष्टेष्वपि मता यत्र रसाद्यनुगमस्फुटः। केन उक्तमिति नास्ति, व्याख्याग्रन्थेषु नास्ति। केनचित् पूर्वकालिकपण्डितेन उक्तं, केन उक्तमिति नास्ति। कीटानुविद्धरत्नादिसाधारण्येन काव्यता काव्यस्य काव्यता काव्यत्वं कथं कीटानुविद्धरत्नादिसमानतया कीटानुविद्धं रत्नं कीटेन रन्ध्रीकृतं यत् रत्नं भवति तत्समानतया काव्यस्यापि काव्यत्वं मन्तव्यम्। कीटानुविद्धरत्नादिसमानतया काव्यस्य काव्यत्वं मन्तव्यम् इति भावः। कीटानुविद्धरत्नादिसाधारण्येन काव्यता दुष्टेष्वपि मता यत्र रसाद्यनुगमस्फुटः। दुष्टेषु अपि यदि काव्यं दुष्टमस्ति चेदपि यत्र रसभावादीनाम् अनुगमः नाम तत्र स्थितिः अवस्थानम् अनुसृति अनुसरणम् अनुगमनं स्पष्टतया अस्ति। रसभावप्रवृत्तयः तत्र सन्ति चेत् दोषः अस्ति चेदपि काव्यता मता सम्मता काव्यत्वमस्ति। दुष्टेषु अपि कीटानुविद्धरत्नादिसाधारण्येन काव्यता अङ्गीकरणीया। यतोहि तत्र शृङ्गारादि रसाः स्फुटाः स्पष्टतया सन्ति। शृङ्गारादयः सन्ति चेत् काव्यस्य काव्यत्वम् अङ्गीकरणीयं। दोषः अस्ति चेत् क्वालिटी न्यूनं भवतु अङ्गीकरणीयं। काव्यस्य काव्यत्वं नास्ति इति न वक्तव्यम्। तो हि कीटेन क्षतं रत्नं रत्नमेव न इति न भवति। तद्वत् दोषेण आक्रान्तं काव्यमपि काव्यमेव न इति न भवति, काव्यं भवति। केनचित् पूर्वकाले अतः उक्तञ्च इति वदति। तस्मिन् अर्थे उक्तं वा न ज्ञायते स्यात्। कीटानुविद्धरत्नादिसमानतया एव काव्यस्यापि काव्यता अङ्गीकरणीया दोषवत्वे अपि। यतोहि रत्ने रत्नत्वसम्पादकः धर्मः यथा तथैव काव्ये काव्यत्वसम्पादकः धर्मः नष्टः नास्ति, जीवन् दृश्यते। तस्मात् काव्यस्य काव्यत्वं तिष्ठति।
रसाद्यनुगमः स्फुटः रस भावादि प्रतीतिः स्पष्टतया अस्ति। तर्हि दोषः अस्ति चेदपि काव्यं काव्यमेव। विश्वनाथात् पूर्वकाले एव केनचित् कृतमिदं पद्यमस्ति श्लोकः। तस्मात् लक्षणवाक्ये तददोषौ शब्दार्थौ इति यदुक्तं तेन तत्र अदोषौ इति अदोषौ सगुणौ क्वापि अनलङ्कृते एवं किमपि उक्तवान् खलु विशेषणत्रयमुक्तं तादृशौ शब्दार्थौ काव्यम् एवमुक्तम्। इदानीम् एतत् विशेष्यं जातं लक्षणवाक्ये विशेषणत्रयमस्ति। तत्र एतत् प्रथमं प्रत्याख्यातं न वक्तव्यं। प्रथमं न वक्तव्यं विशेषणम् अदोषौ इति न वक्तव्यम्। तो हि दोषशून्यं काव्यं दुर्लभम्। किञ्चित् दोषयुक्तम् इति अङ्गीक्रियते चेत् किञ्चित् दोषः अवश्यं स्यात् इति अर्थः भवति। तदा कविः किञ्चित् दोषं कृत्वा एव काव्यं कुर्यात् इति नियमः भवति। कथञ्चित् एवं किमपि सर्कस् यत्किञ्चित् क्रियताम् एतत् न युज्यते। लक्षणवाक्येन वक्तव्यं। कीटानुवेदादिपरिहारः बहु सम्यक् लिखितम्। विशेषणमिदं प्रथमं लक्षणवाक्यस्य इदं निरस्तम्। एतत् सर्वमपि इदानीं खण्ड्यते। सगुणम् अनलङ्कृते पुनः क्वापि यदुक्तं तत् सर्वं डेमालिश्। जलं नास्ति वा? मास्तु तर्हि मास्तु अहं तत्र नक्तम् इत्युक्ते रात्रौ इति अर्थः भवति। नक्तम् इति वा? नक्तं नक्तं रात्रि सत्यं रात्रौ इति सप्तमी भवति। तथैव प्रयोगः। तर्हि तस्य समासे प्रयोगः समासः भवितुं भवति न साकं सत्यं। यथा चन्द्रिका हीनायां रात्रौ इति वक्तुम् इच्छामि। चन्द्रिका हीननक्तम् इति प्रयोगः भवितुं भवति। न सप्तम्यामेव भवति नक्तम्।
सत्यं मया निर्मितमस्ति, अहं न आनीतवान्, निर्मितमस्ति। शुक्रवासरे मम कथम् आफ् क्रियते? रेकार्डर् मया न कदापि न कृतं, मध्ये स्थापयति